एषोचित्पलो दैत्यान् बाल्येऽपि नाशयत्यहो। अग्रे किं कर्म कर्तेति न जाने मुनिसत्तमं। दैत्यानानाविधा दुष्टाः साधु देवद्रुहः खलाः। अतोऽस्य कण्ठे किञ्चित् त्वं रक्षार्थं बद्धमर्हसि। मुनिरुवाच ध्यायेत् सिंहहतं विनायकममुं दिग्बाहुमाद्ये युगे। त्रेतायां तु मयूरवाहनममुं षड्बाहुकं सिद्धिदं। द्वापारे तु गजाननं युगभुजं रक्ताङ्गरागं विभों। तुर्ये तु द्विभुजं सिताङ्गरुचिरं सर्वार्थदं सर्वदा। विनायकः शिखां पातु परमात्मा परात्परः। अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः। ललाटं कश्यपः पातु भ्रियुगं तु महोदरः। नयने भालचन्द्रस्तु गजास्यस्तोष्टपल्लवौ। जिह्वां पातु गणक्रीडश् चिबुकं गिरिजासुतः। वाचं विनायकः पातु दन्तान् रक्षतु विघ्नः। श्रवणौ पाशपाणिस्तु नासिकां चिन्तितार्थदः। गणेशस्तु मुखं कण्ठं पातु देवो गणञ्जयः। स्कन्धौ पातु गजस्कन्धः स्तनौ विघ्नविनाशनः। हृदयं गणनाथस्तु हेरम्बो जठरं महान्। धराधरः पातु पार्श्वौ पृष्ठं विघ्नहरः शुभः। लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः। गणक्रीडो जानुसङ्घे ऊरो मङ्गलमूर्तिमान्। एकदन्तो महाबुद्धिः पादौ गुल्फौ सदावतु। क्षिप्रप्रसादनो बाहु पाणि आशाप्रपूरकः। अङ्गुलिश्च नखान् पातु पद्महस्तोरिनाशनः। सर्वाङ्गानि मयूरेषु विश्वव्यापी सदावतु। अनुक्तमपि यत् स्थानं धूम्रकेतुः सदावतु। आमोदस्त्वग्रतः पातु प्रमोदः पृष्ठतोऽवतु। प्राच्यां रक्षतु बुद्धीशं आग्नेयां सिद्धिदायकः। दक्षिणास्यामुमा पुत्रो नैऋत्यां तु गणेश्वरः। प्रतीच्यां विघ्नहर्ताव्याद् वायव्यां गजकर्णकः। कावेर्यां निधिपः पाया ईशान्यामीशनन्दनः। दिवाव्यादेकदन्तस्तु रात्रौ सन्ध्यासु विघ्नहृतं। राक्षसासुरवेतालं ग्रहभूतपिशाचतः। पाशाङ्कुशधरः पातु रजः सत्त्वतमः स्मृतिः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्ति तथा कुलं। वपुर्धनं च धान्यं च गृहान् दारान् सुतान् सखीन्। सर्वायुधधरः पौत्रान् मयूरेशोऽवतात् सदा। कपिलो जादिकं पातु गजाश्वान् विकटोऽवतु। भूर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधीः न भयं जायते तस्य यक्षरक्ष्यः पिशाचतः। त्रिसन्ध्यं जपते यस्तु वज्रसारतनुर्भवेत्। यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत्। युद्धकाले पठेद्यस्तु विजयं चाप्नुयाद्द्रुतं। मारणोच्चाटकाकर्षस्तम्भमोहनकर्मणि सप्तवारं जपेदेतद्दिनानामेकविंशतिं। तत्तत्फलवाप्नोति साधको नात्र संशयः। एकविंशतिवारं च पठेत्तावद्दिनानि यः। कारागृहे गतं सद्यो राज्ञा वध्यं च मोचयेत्। राजदर्शनवेलायां पठेदेतत्त्रिवारतः।
स राजसं वशं नीत्वा प्रकृतिश्च सभां जयेत्। इदं गणेशकवचं कश्यपेन समीरितं मुदगलाय च ये नाथ माण्डव्याय महर्षये। मह्यं सप्राहु कृपया कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय देयं श्रद्धावते शुभं। यस्यानेन कृता रक्षा न बाधास्य भवेत् क्वचित्। राक्षसासुरवेतालं दैत्यदानवसम्भवा एषोचित्पलो दैत्यान् बाल्येऽपि नाशयत्यहो। अग्रे किं कर्म कर्तेति न जाने मुनिसत्तमं। दैत्या नानाविधा दुष्टाः साधु देवद्रुहः खलाः। अतोऽस्य कण्ठे किञ्चित् त्वं रक्षार्थं बद्धमर्हसि। मुनिरुवाच ध्यायेत् सिंहहतं विनायकममुं दिग्बाहुमाद्ये युगे। त्रेतायां तु मयूरवाहनममुं षड्बाहुकं सिद्धिदं। द्वापारे तु गजाननं युगभुजं रक्ताङ्गरागं विभों। तुर्ये तु द्विभुजं सिताङ्गरुचिरं सर्वार्थदं सर्वदा। विनायकः शिखां पातु परमात्मा परात्परः। अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः। ललाटं कश्यपः पातु भ्रियुगं तु महोदरः। नयने भालचन्द्रस्तु गजास्यस्तोष्टपल्लवौ। जिह्वां पातु गणक्रीडश्चिबुकं गिरिजासुतः। वाचं विनायकः पातु दन्तान् रक्षतु विघ्नः। श्रवणौ पाशपाणिस्तु नासिकां चिन्तितार्थदः। गणेशस्तु मुखं कण्ठं पातु देवो गणञ्जयः। स्कन्धौ पातु गजस्कन्धः स्तनौ विघ्नविनाशनः। हृदयं गणनाथस्तु हेरम्बो जठरं महान्। धराधरः पातु पार्श्वौ पृष्ठं विघ्नहरः शुभः। लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः। गणक्रीडो जानुसङ्घे ओरो मङ्गलमूर्तिमान्। एकदन्तो महाबुद्धिः पादौ गुल्फौ सदावतु। क्षिप्रप्रसादनो बाहु पाणि आशाप्रपूरकः। अङ्गुलिश्च नखान् पातु पद्महस्तोरिनाशनः। सर्वाङ्गानि मयूरेषु विश्वव्यापी सदावतु। अनुक्तमपि यत् स्थानं धूम्रकेतुः सदावतु। आमोदस्त्वग्रतः पातु प्रमोदः पृष्ठतोऽवतु। प्राच्यां रक्षतु बुद्धीशम् आग्नेयां सिद्धिदायकः। दक्षिणास्यामुमा पुत्रो नैऋत्यां तु गणेश्वरः। प्रतीच्यां विघ्नहर्ताव्याद् वायव्यां गजकर्णकः। कावेर्यां निधिपः पाया ईशान्यामीशनन्दनः। दिवाव्यादेकदन्तस्तु रात्रौ सन्ध्यासु विघ्नहृतं। राक्षसासुरवेतालं ग्रहभूतपिशाचतः। पाशाङ्कुशधरः पातु रजः सत्त्वतमः स्मृतिः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्ति तथा कुलं। वपुर्धनं च धान्यं च गृहां दारान् सुतान् सखीन्। सर्वायुधधरः पौत्रान् मयूरेशोऽवतात् सदा। कपिलोजादिकं पातु गजाश्वान्विकटोऽवतु। भूर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधीः न भयं जायते तस्य यक्षरक्ष्यः पिशाचतः। त्रिसन्ध्यं जपते यस्तु वज्रसारतनुर्भवेत्। यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत्।
युद्धकाले पठेद्यस्तु विजयं चाप्नुयाद्रुतं मारणोच्चाटकाकर्षस्तम्भमोहनकर्मणि सप्तवारं जपेदेतद्दिनानामेकविंशतिं तत्तत्फलवाप्नोति साधको नात्र संशयः एकविंशतिवारं च पठेत्तावद्दिनानि यः कारागृहगतं सद्यो राज्ञा वध्यं च मोचयेत् राजदर्शनवेलायां पठेदेतत्त्रिवारतः स राजसंवशं नीत्वा प्रकृतिश्च सभां जयेत् इदं गणेशकवचं कश्यपेन समीरितं मुदगलाय च ये नाथ माण्डव्याय महर्षये मह्यं सप्राहु कृपया कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय देयं श्रद्धावते शुभं यस्यानेन कृता रक्षा न बाधास्य भवेत् क्वचित् राक्षसासुरवेतालं दैत्यदानवसम्भवा एषोचित्फलो दैत्यान् बाल्येऽपि नाशयत्यहो अग्रे किं कर्म कर्तेति न जाने मुनिसत्तमं दैत्यानानाविधा दुष्टाः साधु देवद्रुहः खलाः अतोऽस्य कण्ठे किञ्चित् त्वं रक्षार्थं बद्धमर्हसि मुनिरुवाच ध्यायेत् सिंहहतं विनायकममुं दिग्बाहुमाद्ये युगे त्रेतायां तु मयूरवाहनममुं षड्बाहुकं सिद्धिदं द्वापारे तु गजाननं युगभुजं रक्ताङ्गरागं विभों तुर्ये तु द्विभुजं सिताङ्गरुचिरं सर्वार्थदं सर्वदा विनायकः शिखां पातु परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः ललाटं कश्यपः पातु भ्रियुगं तु महोदरः नयने भालचन्द्रस्तु गजास्यस्तोष्टपल्लवौ जिह्वां पातु गणक्रीडश्चिबुकं गिरिजासुतः वाचं विनायकः पातु दन्तान् रक्षतु विघ्नः श्रवणौ पाशपाणिस्तु नासिकां चिन्तितार्थदः गणेशस्तु मुखं कण्ठं पातु देवो गणञ्जयः स्कन्धौ पातु गजस्कन्धः स्तनौ विघ्नविनाशनः हृदयं गणनाथस्तु हेरम्बो जठरं महान् धराधरः पातु पार्श्वौ पृष्ठं विघ्नहरः शुभः लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः गणक्रीडो जानुसङ्घे ऊरो मङ्गलमूर्तिमान् एकदन्तो महाबुद्धिः पादौ गुल्फौ सदावतु क्षिप्रप्रसादनो बाहु पाणि आशाप्रपूरकः अङ्गुलिश्च नखान् पातु पदमहस्तोरिनाशनः सर्वाङ्गानि मयूरेषु विश्वव्यापी सदावतु अनुक्तमपि यत् स्थानं धूम्रकेतुः सदावतु आमोदस्त्वग्रतः पातु प्रमोदः पृष्ठतोऽवतु प्राच्यां रक्षतु बुद्धीशम् आग्नेयां सिद्धिदायकः दक्षिणास्यामुमा पुत्रो नैऋत्यां तु गणेश्वरः प्रतीच्यां विघ्नहर्ताव्याद् वायव्यां गजकर्णकः कावेर्यां निधिपः पाया दीशान्यामीशनन्दनः दिवाव्यादेकदन्तस्तु रात्रौ सन्ध्यासु विघ्नहृतं राक्षसासुरवेतालं ग्रहभूतपिशाचतः पाशाङ्कुशधरः पातु रजः सत्त्वतमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्ति तथा कुलं
वपुर्धनं च धान्यं च गृहान् दारान् सुतान् सखीन् सर्वायुधधरः पौत्रान् मयूरेशो वतात् सदा कपिलो जादिकं पातु गजाश्वान् विकटोऽवतु भूर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधीः न भयं जायते तस्य यक्षरक्ष्यः पिशाचतः त्रिसन्ध्यं जपते यस्तु वज्रसारतनुर्भवेत् यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेद्यस्तु विजयं चाप्नुयाद्रुतं मारणोच्चाटकाकर्षस्तम्भमोहनकर्मणि सप्तवारं जपेदेतद्दिनानामेकविंशतिं तत्तत्फलवाप्नोति साधको नात्र संशयः एकविंशतिवारं च पठेत्तावद्दिनानि यः कारागृहगतं सद्यो राज्ञा वध्यं च मोचयेत् राजदर्शनवेलायां पठेदेतत्त्रिवारतः स राजसं वशं नीत्वा प्रकृतिश्च सभां जयेत् इदं गणेशकवचं कश्यपेन समीरितं मुदगलाय च ये नाथ माण्डव्याय महर्षये मह्यं सप्राहु कृपया कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय देयं श्रद्धावते शुभं यस्यानेन कृता रक्षा न बाधास्य भवेत् क्वचित् राक्षसासुरवेतालं दैत्यदानवसम्भवा एषोचित्फलो दैत्यान् बाल्येऽपि नाशयत्यहो अग्रे किं कर्म कर्तेति न जाने मुनिसत्तमं दैत्यानानाविधा दुष्टाः साधु देवद्रुहः खलाः अतोऽस्य कण्ठे किञ्चित् त्वं रक्षार्थं बद्धमर्हसि मुनिरुवाच ध्यायेत् सिंहहतं विनायकममुं दिग्बाहुमाद्ये युगे त्रेतायां तु मयूरवाहनममुं षड्बाहुकं सिद्धिदं द्वापारे तु गजाननं युगभुजं रक्ताङ्गरागं विभों तुर्ये तु द्विभुजं सिताङ्गरुचिरं सर्वार्थदं सर्वदा विनायकः शिखां पातु परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः ललाटं कश्यपः पातु भ्रियुगं तु महोदरः नयने भालचन्द्रस्तु गजास्यस्तोष्टपल्लवौ जिह्वां पातु गणक्रीडश् चिबुकं गिरिजासुतः वाचं विनायकः पातु दन्तान् रक्षतु विघ्नः श्रवणौ पाशपाणिस्तु नासिकां चिन्तितार्थदः गणेशस्तु मुखं कण्ठं पातु देवो गणञ्जयः स्कन्धौ पातु गजस्कन्धः स्तनौ विघ्नविनाशनः हृदयं गणनाथस्तु हेरम्बो जठरं महान् धराधरः पातु पार्श्वौ पृष्ठं विघ्नहरः शुभः लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः गणक्रीडो जानुसङ्घे ऊरो मङ्गलमूर्तिमान् एकदन्तो महाबुद्धिः पादौ गुल्फौ सदावतु क्षिप्रप्रसादनो बाहु पाणि आशाप्रपूरकः अङ्गुलिश्च नखान् पातु पदमहस्तोरिनाशनः सर्वाङ्गानि मयूरेषु विश्वव्यापी सदावतु अनुक्तमपि यत् स्थानं धूम्रकेतुः सदावतु आमोदस्त्वग्रतः पातु प्रमोदः पृष्ठतोऽवतु प्राच्यां रक्षतु बुद्धीशाम् आग्नेयां सिद्धिदायकः दक्षिणास्यामुमा पुत्रो
नैऋत्यां तु गणेश्वरः प्रतीच्यां विघ्नहर्ताव्याद् वायव्यां गजकर्णकः कावेर्यां निधिपः पाया ईशान्यामीशनन्दनः दिवाव्यादेकदन्तस्तु रात्रौ सन्ध्यासु विघ्नहृतं राक्षसासुरवेतालं ग्रहभूतपिशाचतः पाशाङ्कुशधरः पातु रजः सत्त्वतमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्ति तथा कुलं वपुर्धनं च धान्यं च गृहान् दारान् सुतान् सखीन् सर्वायुधधरः पौत्रान् मयूरेशोऽवतात् सदा कपिलो जादिकं पातु गजाश्वान् विकटोऽवतु भूर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधीः न भयं जायते तस्य यक्षरक्ष्यः पिशाचतः त्रिसन्ध्यं जपते यस्तु वज्रसारतनुर्भवेत् यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेद्यस्तु विजयं चाप्नुयाद्रुतं मारणोच्चाटकाकर्षस्तम्भमोहनकर्मणि सप्तवारं जपेदेतद्दिनानामेकविंशतिं तत्तत्फलवाप्नोति साधको नात्र संशयः एकविंशतिवारं च पठेत्तावद्दिनानि यः कारागृहगतं सद्यो राज्ञा वध्यं च मोचयेत् राजदर्शनवेलायां पठेदेतत्त्रिवारतः स राजसं वशं नीत्वा प्रकृतेश्च सभां जयेत् इदं गणेशकवचं कश्यपेन समीरितं मुदगलाय च ये नाथ माण्डव्याय महर्षये मह्यं सप्राहु कृपया कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय देयं श्रद्धावते शुभं यस्यानेन कृता रक्षा न बाधास्य भवेत् क्वचित् राक्षसासुरवेतालं दैत्यदानवसम्भवा एषोचित्पलो दैत्यान् बाल्येऽपि नाशयत्यहो अग्रे किं कर्म कर्तेति न जाने मुनिसत्तमं दैत्यानानाविधा दुष्टाः साधु देवद्रुहः खलाः अतोऽस्य कण्ठे किञ्चित् त्वं रक्षार्थं बद्धमर्हसि मुनिरुवाच ध्यायेत् सिंहहतं विनायकममुं दिग्बाहुमाद्ये युगे त्रेतायां तु मयूरवाहनममुं षड्बाहुकं सिद्धिदं द्वापारे तु गजाननं युगभुजं रक्ताङ्गरागं विभों तुर्ये तु द्विभुजं सिताङ्गरुचिरं सर्वार्थदं सर्वदा विनायकः शिखां पातु परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः ललाटं कश्यपः पातु भ्रियुगं तु महोदरः नयने भालचन्द्रस्तु गजास्यस्तोष्टपल्लवौ जिह्वां पातु गणक्रीडश्चिबुकं गिरिजासुतः वाचं विनायकः पातु दन्तान् रक्ष्यतु विघ्नः श्रवणौ पाशपाणिस्तु नासिकां चिन्तितार्थदः गणेशस्तु मुखं कण्ठं पातु देवो गणञ्जयः स्कन्धौ पातु गजस्कन्धः स्तनौ विघ्नविनाशनः हृदयं गणनाथस्तु हेरम्बो जठरं महान् धराधरः पातु पार्श्वौ पृष्ठं विघ्नहरः शुभः लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः गणक्रीडो जानुसङ्घे ऊरो मङ्गलमूर्तिमान् एकदन्तो महाबुद्धिः पादौ गुल्फौ सदावतु
क्षप्रप्रसादनो बाहु पाणि आशाप्रपूरकः अङ्गुलिश्च नखान् पातु पद्महस्तोरिनाशनः सर्वाङ्गानि मयूरेषु विश्वव्यापी सदावतु अनुक्तमपि यत् स्थानं धूम्रकेतुः सदावतु आमोदस्त्वग्रतः पातु प्रमोदः पृष्ठतोऽवतु प्राच्यां रक्षतु बुद्धीशाम् आग्नेयां सिद्धिदायकः दक्षिणास्यामुमा पुत्रो नैऋत्यां तु गणेश्वरः प्रतीच्यां विघ्नहर्ताव्याद् वायव्यां गजकर्णकः कावेर्यां निधिपः पायादीशान्यामीशनन्दनः दिवाव्यादेकदन्तस्तु रात्रौ सन्ध्यासु विघ्नहृतं राक्षसासुरवेतालं ग्रहभूतपिशाचतः पाशाङ्कुशधरः पातु रजः सत्त्वतमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्ति तथा कुलं वपुर्धनं च धान्यं च गृहां दारान् सुतान् सखीन् सर्वायुधधरः पौत्रान् मयूरेशो वतात् सदा कपिलोजादिकं पातु गजाश्वान् विकटोऽवतु भूर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधीः न भयं जायते तस्य यक्षरक्ष्यः पिशाचतः त्रिसन्ध्यं जपते यस्तु वज्रसारतनुर्भवेत् यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेद्यस्तु विजयं चाप्नुयाद्रुतं मारणोच्चाटकाकर्षस्तम्भमोहनकर्मणि सप्तवारं जपेदेतद्दिनानामेकविंशतिं तत्तत्फलवाप्नोति साधको नात्र संशयः एकविंशतिवारं च पठेत्तावद्दिनानि यः कारागृहगतं सद्यो राज्ञा वध्यं च मोचयेत् राजदर्शनवेलायां पठेदेतत्त्रिवारतः स राजसंवशं नीत्वा प्रकृतेश्च सभां जयेत् इदं गणेशकवचं कश्यपेन समीरितं मुदगलाय च ये नाथ माण्डव्याय महर्षये मह्यं सप्राहु कृपया कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय देयं श्रद्धावते शुभं यस्यानेन कृता रक्षा न बाधास्य भवेत् क्वचित् राक्षसासुरवेतालं दैत्यदानवसम्भवा एषोचित्फलो दैत्यान् बाल्येऽपि नाशयत्यहो अग्रे किं कर्म कर्तेति न जाने मुनिसत्तमं दैत्यानानाविधा दुष्टाः साधु देवद्रुहः खलाः अतोऽस्य कण्ठे किञ्चित् त्वं रक्षार्थं बद्धमर्हसि मुनिरुवाच ध्यायेत् सिंहहतं विनायकममुं दिग्बाहुमाद्ये युगे त्रेतायां तु मयूरवाहनममुं षड्बाहुकं सिद्धिदं द्वापारे तु गजाननं युगभुजं रक्ताङ्गरागं विभों तुर्ये तु द्विभुजं सिताङ्गरुचिरं सर्वार्थदं सर्वदा विनायकः शिखां पातु परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः ललाटं कश्यपः पातु भ्रियुगं तु महोदरः नयने भालचन्द्रस्तु गजास्यस्तोष्टपल्लवौ जिह्वां पातु गणक्रीडश्चिबुकं गिरिजासुतः वाचं विनायकः पातु दन्तान् रक्ष्यतु विघ्नः श्रवणौ पाशपाणिस्तु नासिकां चिन्तितार्थदः
गणेशस्तु मुखं कण्ठं पातु देवो गणञ्जयः स्कन्धौ पातु गजस्कन्धः स्तनौ विघ्नविनाशनः हृदयं गणनाथस्तु हेरम्बो जठरं महान् धराधरः पातु पार्श्वौ पृष्ठं विघ्नहरः शुभः लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः गणक्रीडो जानुसङ्घे ओरो मङ्गलमूर्तिमान् एकदन्तो महाबुद्धिः पादौ गुल्फौ सदावतु क्षप्रप्रसादनो बाहु पाणि आशाप्रपूरकः अङ्गुलिश्च नखान् पातु पदमहस्तोरिनाशनः सर्वाङ्गानि मयूरेषु विश्वव्यापी सदावतु अनुक्तमपि यत् स्थानं धूम्रकेतुः सदावतु आमोदस्त्वग्रतः पातु प्रमोदः पृष्ठतोऽवतु प्राच्यां रक्षतु बुद्धीशाम् आग्नेयां सिद्धिदायकः दक्षिणास्यामुमा पुत्रो नैऋत्यां तु गणेश्वरः प्रतीच्यां विघ्नहर्ताव्याद् वायव्यां गजकर्णकः कावेर्यां निधिपः पाया ईशान्यामीशनन्दनः दिवाव्यादेकदन्तस्तु रात्रौ सन्ध्यासु विघ्नहृतं राक्षसासुरवेतालं ग्रहभूतपिशाचतः पाशाङ्कुशधरः पातु रजः सत्त्वतमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्ति तथा कुलं वपुर्धनं च धान्यं च गृहान् दारान् सुतान् सखीन् सर्वायुधधरः पौत्रान् मयूरेशो वतात् सदा कपिलो जादिकं पातु गजाश्वान् विकटोऽवतु भूर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधीः न भयं जायते तस्य यक्षरक्ष्यः पिशाचतः त्रिसन्ध्यं जपते यस्तु वज्रसारतनुर्भवेत् यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेद्यस्तु विजयं चाप्नुयाद्रुतं मारणोच्चाटकाकर्षस्तम्भमोहनकर्मणि सप्तवारं जपेदेतद्दिनानामेकविंशतिं तत्तत्फलवाप्नोति साधको नात्र संशयः एकविंशतिवारं च पठेत्तावद्दिनानि यः कारागृहे गतं सद्यो राज्ञा वध्यं च मोचयेत् राजदर्शनवेलायां पठेदेतत्त्रिवारतः स राजसंवशं नीत्वा प्रकृतिश्च सभां जयेत् इदं गणेशकवचं कश्यपेन समीरितं मुदगलाय च ये नाथ माण्डव्याय महर्षये मह्यं सप्राहु कृपया कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय देयं श्रद्धावते शुभं यस्यानेन कृता रक्षा न बाधास्य भवेत् क्वचित् राक्षसासुरवेतालं दैत्यदानवसम्भवा एषोचित्पलो दैत्यान् बाल्येऽपि नाशयत्यहो अग्रे किं कर्म कर्तेति न जाने मुनिसत्तमं दैत्यानानाविधा दुष्टाः साधुदेवद्रुहः खलाः अतोऽस्य कण्ठे किञ्चित् त्वं रक्षार्थं बद्धमर्हसि मुनिरुवाच ध्यायेत् सिंहहतं विनायकममुं दिग्बाहुमाद्ये युगे त्रेतायां तु मयूरवाहनममुं षड्बाहुकं सिद्धिदं द्वापारे तु गजाननं युगभुजं रक्ताङ्गरागं विभों तुर्ये तु द्विभुजं सिताङ्गरुचिरं सर्वार्थदं सर्वदा
विनायकः शिखां पातु परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः ललाटं कश्यपः पातु भ्रियुगं तु महोदरः नयने भालचन्द्रस्तु गजास्यस्तोष्टपल्लवौ जिह्वां पातु गणक्रीडश् चिबुकं गिरिजासुतः वाचं विनायकः पातु दन्तान् रक्षतु विघ्नः श्रवणौ पाशपाणिस्तु नासिकां चिन्तितार्थदः गणेशस्तु मुखं कण्ठं पातु देवो गणञ्जयः स्कन्धौ पातु गजस्कन्धः स्तनौ विघ्नविनाशनः हृदयं गणनाथस्तु हेरम्बो जठरं महान् धराधरः पातु पार्श्वौ पृष्ठं विघ्नहरः शुभः लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः गणक्रीडो जानुसङ्घे ऊरो मङ्गलमूर्तिमान् एकदन्तो महाबुद्धिः पादौ गुल्फौ सदावतु क्षिप्रप्रसादनो बाहु पाणि आशाप्रपूरकः अङ्गुलिश्च नखान् पातु पद्महस्तोरिनाशनः सर्वाङ्गानि मयूरेषु विश्वव्यापी सदावतु अनुक्तमपि यत् स्थानं धूम्रकेतुः सदावतु आमोदस्त्वग्रतः पातु प्रमोदः पृष्ठतोऽवतु प्राच्यां रक्षतु बुद्धीशाम् आग्नेयां सिद्धिदायकः दक्षिणास्यामुमा पुत्रो नैऋत्यां तु गणेश्वरः प्रतीच्यां विघ्नहर्ताव्याद् वायव्यां गजकर्णकः कावेर्यां निधिपः पाया ईशान्यामीशनन्दनः दिवाव्यादेकदन्तस्तु रात्रौ सन्ध्यासु विघ्नहृतं राक्षसासुरवेतालं ग्रहभूतपिशाचतः पाशाङ्कुशधरः पातु रजः सत्त्वतमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्ति तथा कुलं वपुर्धनं च धान्यं च गृहान् दारान् सुतान् सखीन् सर्वायुधधरः पौत्रान् मयूरेशोऽवतात् सदा कपिलो जादिकं पातु गजाश्वान् विकटोऽवतु भूर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधीः न भयं जायते तस्य यक्षरक्ष्यः पिशाचतः त्रिसन्ध्यं जपते यस्तु वज्रसारतनुर्भवेत् यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेद्यस्तु विजयं चाप्नुयाद्रुतं मारणोच्चाटकाकर्षस्तम्भमोहनकर्मणि सप्तवारं जपेदेतद्दिनानामेकविंशतिं तत्तत्फलवाप्नोति साधको नात्र संशयः एकविंशतिवारं च पठेत्तावद्दिनानि यः कारागृहे गतं सद्यो राज्ञा वध्यं च मोचयेत् राजदर्शनवेलायां पठेदेतत्त्रिवारतः स राजसंवशं नीत्वा प्रकृतेश्च सभां जयेत् इदं गणेशकवचं कश्यपेन समीरितं मुदगलाय च ये नाथ माण्डव्याय महर्षये मह्यं सप्राहु कृपया कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय देयं श्रद्धावते शुभं यस्यानेन कृता रक्षा न बाधास्य भवेत् क्वचित् राक्षसासुरवेतालं दैत्यदानवसम्भवा एषोचित्फलो दैत्यान् बाल्येऽपि नाशयत्यहो अग्रे किं कर्म कर्तेति न जाने मुनिसत्तमं
दैत्यानानाविधा दुष्टाः साधु देवद्रुहः खलाः अतोऽस्य कण्ठे किञ्चित् त्वं रक्षार्थं बद्धमर्हसि। मुनिरुवाच ध्यायेत् सिंहहतं विनायकममुं दिग्बाहुमाद्ये युगे। त्रेतायां तु मयूरवाहनममुं षड्बाहुकं सिद्धिदम्। द्वापारे तु गजाननं युगभुजं रक्ताङ्गरागं विभो। तुर्ये तु द्विभुजं सिताङ्गरुचिरं सर्वार्थदं सर्वदा। विनायकः शिखां पातु परमात्मा परात्परः। अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः। ललाटं कश्यपः पातु भ्रियुगं तु महोदरः। नयने भालचन्द्रस्तु गजास्यस्तोष्टपल्लवौ। जिह्वां पातु गणक्रीडश् चिबुकं गिरिजासुतः। वाचं विनायकः पातु दन्तान् रक्ष्यतु विघ्नः। श्रवणौ पाशपाणिस्तु नासिकां चिन्तितार्थदः। गणेशस्तु मुखं कण्ठं पातु देवो गणञ्जयः। स्कन्धौ पातु गजस्कन्धः स्तनौ विघ्नविनाशनः। हृदयं गणनाथस्तु हेरम्बो जठरं महान्। धराधरः पातु पार्श्वौ पृष्ठं विघ्नहरः शुभः। लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः। गणक्रीडो जानुसङ्घे ओरो मङ्गलमूर्तिमान्। एकदन्तो महाबुद्धिः पादौ गुल्फौ सदावतु। क्षिप्रप्रसादनो बाहु पाणि आशाप्रपूरकः। अङ्गुलिश्च नखान् पातु पद्महस्तोरिनाशनः। सर्वाङ्गानि मयूरेषु विश्वव्यापी सदावतु। अनुक्तमपि यत् स्थानं धूम्रकेतुः सदावतु। आमोदस्त्वग्रतः पातु प्रमोदः पृष्ठतोऽवतु। प्राच्यां रक्ष्यतु बुद्धीशाम् आग्नेयां सिद्धिदायकः। दक्षिणास्यामुमापुत्रो नैऋत्यां तु गणेश्वरः। प्रतीच्यां विघ्नहर्ताव्याद् वायव्यां गजकर्णकः। कावेर्यां निधिपः पायादीशान्यामीशनन्दनः। दिवाव्यादेकदन्तस्तु रात्रौ सन्ध्यासु विघ्नहृतं। राक्षसासुरवेतालं ग्रहभूतपिशाचतः। पाशाङ्कुशधरः पातु रजः सत्त्वतमः स्मृतिः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्ति तथा कुलं। वपुर्धनं च धान्यं च गृहां दारान् सुतान् सखीन्। सर्वायुधधरः पौत्रान् मयूरेशोऽवतात् सदा। कपिलोजादिकं पातु गजाश्वान्विकटोऽवतु। भूर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधीः न भयं जायते तस्य यक्षरक्ष्यः पिशाचतः। त्रिसन्ध्यं जपते यस्तु वज्रसारतनुर्भवेत्। यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत्। युद्धकाले पठेद्यस्तु विजयं चाप्नुयाद्रुतं। मारणोच्चाटकाकर्षस्तम्भमोहनकर्मणि सप्तवारं जपेदेतद्दिनानामेकविंशतिं। तत्तत्फलवाप्नोति साधको नात्र संशयः। एकविंशतिवारं च पठेत्तावद्दिनानि यः। कारागृहगतं सद्यो राज्ञा वध्यं च मोचयेत्। राजदर्शनवेलायां पठेदेतत्त्रिवारतः। स राजसंवशं नीत्वा प्रकृतेश्च सभां जयेत्। इदं गणेशकवचं कश्यपेन समीरितं
मुदगलाय च ये नाथ माण्डव्याय महर्षये मह्यं सप्राहु कृपया कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय देयं श्रद्धावते शुभं यस्यानेन कृता रक्षा न बाधास्य भवेत् क्वचित् राक्षसासुरवेतालं दैत्यदानवसम्भवा एषोचित्फलो दैत्यान् बाल्येऽपि नाशयत्यहो अग्रे किं कर्म कर्तेति न जाने मुनिसत्तमं दैत्यानानाविधा दुष्टाः साधु देवद्रुहः खलाः अतोऽस्य कण्ठे किञ्चित् त्वं रक्षार्थं बद्धमर्हसि मुनिरुवाच ध्यायेत् सिंहहतं विनायकममुं दिग्बाहुमाद्ये युगे त्रेतायां तु मयूरवाहनममुं षड्बाहुकं सिद्धिदं द्वापारे तु गजाननं युगभुजं रक्ताङ्गरागं विभों तुर्ये तु द्विभुजं सिताङ्गरुचिरं सर्वार्थदं सर्वदा विनायकः शिखां पातु परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः ललाटं कश्यपः पातु भ्रियुगं तु महोदरः नयने भालचन्द्रस्तु गजास्यस्तोष्टपल्लवौ जिह्वां पातु गणक्रीडश्चिबुकं गिरिजासुतः वाचं विनायकः पातु दन्तान् रक्षतु विघ्नः श्रवणौ पाशपाणिस्तु नासिकां चिन्तितार्थदः गणेशस्तु मुखं कण्ठं पातु देवो गणञ्जयः स्कन्धौ पातु गजस्कन्धः स्तनौ विघ्नविनाशनः हृदयं गणनाथस्तु हेरम्बो जठरं महान् धराधरः पातु पार्श्वौ पृष्ठं विघ्नहरः शुभः लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः गणक्रीडो जानुसङ्घे ओरो मङ्गलमूर्तिमान् एकदन्तो महाबुद्धिः पादौ गुल्फौ सदावतु क्षिप्रप्रसादनो बाहु पाणि आशाप्रपूरकः अङ्गुलिश्च नखान् पातु पदमहस्तोरिनाशनः सर्वाङ्गानि मयूरेषु विश्वव्यापी सदावतु अनुक्तमपि यत् स्थानं धूम्रकेतुः सदावतु आमोदस्त्वग्रतः पातु प्रमोदः पृष्ठतोऽवतु प्राच्यां रक्षतु बुद्धीशम् आग्नेयां सिद्धिदायकः दक्षिणास्यामुमापुत्रो नैऋत्यां तु गणेश्वरः प्रतीच्यां विघ्नहर्ताव्याद् वायव्यां गजकर्णकः कावेर्यां निधिपः पाया दीशान्यामीशनन्दनः दिवाव्यादेकदन्तस्तु रात्रौ सन्ध्यासु विघ्नहृतं राक्षसासुरवेतालं ग्रहभूतपिशाचतः पाशाङ्कुशधरः पातु रजः सत्त्वतमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्ति तथा कुलं वपुर्धनं च धान्यं च गृहान् दारान् सुतान् सखीन् सर्वायुधधरः पौत्रान् मयूरेशो वतात् सदा कपिलो जादिकं पातु गजाश्वान् विकटोऽवतु भूर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधीः न भयं जायते तस्य यक्षरक्ष्यः पिशाचतः त्रिसन्ध्यं जपते यस्तु वज्रसारतनुर्भवेत् यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेद्यस्तु विजयं चाप्नुयाद्रुतं मारणोच्चाटकाकर्षस्तम्भमोहनकर्मणि
सप्तवारं जपेदेतद्दिनानामेकविंशतिं तत्तत्फलवाप्नोति साधको नात्र संशयः। एकविंशतिवारं च पठेत्तावद्दिनानि यः कारागृहे गतं सद्यो राज्ञा वध्यं च मोचयेत्। राजदर्शनवेलायां पठेदेतत्त्रिवारतः स राजसंवशं नीत्वा प्रकृतिश्च सभां जयेत्। इदं गणेशकवचं कश्यपेन समीरितं मुदगलाय च ये नाथ माण्डव्याय महर्षये। मह्यं सप्राहु कृपया कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय देयं श्रद्धावते शुभं। यस्यानेन कृता रक्षा न बाधास्य भवेत् क्वचित्। राक्षसासुरवेतालं दैत्यदानवसम्भवा एषोचित्पलो दैत्यान् बाल्येऽपि नाशयत्यहो। अग्रे किं कर्म कर्तेति न जाने मुनिसत्तमं दैत्यानानाविधा दुष्टाः साधु देवद्रुहः खलाः। अतोऽस्य कण्ठे किञ्चित् त्वं रक्षार्थं बद्धमर्हसि। मुनिरुवाच ध्यायेत् सिंहहतं विनायकममुं दिग्बाहुमाद्ये युगे। त्रेतायां तु मयूरवाहनममुं षड्बाहुकं सिद्धिदं। द्वापारे तु गजाननं युगभुजं रक्ताङ्गरागं विभों। तुर्ये तु द्विभुजं सिताङ्गरुचिरं सर्वार्थदं सर्वदा। विनायकः शिखां पातु परमात्मा परात्परः। अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः। ललाटं कश्यपः पातु भ्रियुगं तु महोदरः। नयने भालचन्द्रस्तु गजास्यस्तोष्टपल्लवौ। जिह्वां पातु गणक्रीडश् चिबुकं गिरिजासुतः। वाचं विनायकः पातु दन्तान् रक्षतु विघ्नः। श्रवणौ पाशपाणिस्तु नासिकां चिन्तितार्थदः। गणेशस्तु मुखं कण्ठं पातु देवो गणञ्जयः। स्कन्धौ पातु गजस्कन्धः स्तनौ विघ्नविनाशनः। हृदयं गणनाथस्तु हेरम्बो जठरं महान्। धराधरः पातु पार्श्वौ पृष्ठं विघ्नहरः शुभः। लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः। गणक्रीडो जानुसङ्घे ऊरो मङ्गलमूर्तिमान्। एकदन्तो महाबुद्धिः पादौ गुल्फौ सदावतु। क्षिप्रप्रसादनो बाहु पाणि आशाप्रपूरकः। अङ्गुलिश्च नखान् पातु पद्महस्तोरिनाशनः। सर्वाङ्गानि मयूरेषु विश्वव्यापी सदावतु। अनुक्तमपि यत् स्थानं धूम्रकेतुः सदावतु। आमोदस्त्वग्रतः पातु प्रमोदः पृष्ठतोऽवतु। प्राच्यां रक्षतु बुद्धीशां आग्नेयां सिद्धिदायकः। दक्षिणास्यामुमा पुत्रो नैऋत्यां तु गणेश्वरः। प्रतीच्यां विघ्नहर्ताव्याद् वायव्यां गजकर्णकः। कावेर्यां निधिपः पाया ईशान्यामीशनन्दनः। दिवाव्यादेकदन्तस्तु रात्रौ सन्ध्यासु विघ्नहृतं। राक्षसासुरवेतालं ग्रहभूतपिशाचतः। पाशाङ्कुशधरः पातु रजः सत्त्वतमः स्मृतिः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्ति तथा कुलं। वपुर्धनं च धान्यं च गृहान् दारान् सुतान् सखीन्। सर्वायुधधरः पौत्रान् मयूरेशो वतात् सदा।
कपिलोजादिकं पातु गजाश्वान्विकटोऽवतु भूर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधीः न भयं जायते तस्य यक्षरक्ष्यः पिशाचतः त्रिसन्ध्यं जपते यस्तु वज्रसारतनुर्भवेत् यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेद्यस्तु विजयं चाप्नुयाद्रुतं मारणोच्चाटकाकर्षस्तम्भमोहनकर्मणि सप्तवारं जपेदेतद्दिनानामेकविंशतिं तत्तत्फलवाप्नोति साधको नात्र संशयः एकविंशतिवारं च पठेत्तावद्दिनानि यः कारागृहे गतं सद्यो राज्ञा वध्यं च मोचयेत् राजदर्शनवेलायां पठेदेतत्त्रिवारतः स राजसं वशं नीत्वा प्रकृतिश्च सभां जयेत् इदं गणेशकवचं कश्यपेन समीरितं मुदगलाय च ये नाथ माण्डव्याय महर्षये मह्यं सप्राहु कृपया कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय देयं श्रद्धावते शुभं यस्यानेन कृता रक्षा न बाधास्य भवेत् क्वचित् राक्षसासुरवेतालं दैत्यदानवसम्भवा एषोचित्फलो दैत्यान् बाल्येऽपि नाशयत्यहो अग्रे किं कर्म कर्तेति न जाने मुनिसत्तमं दैत्यानानाविधा दुष्टाः साधु देवद्रुहः खलाः अतोऽस्य कण्ठे किञ्चित् त्वं रक्षार्थं बद्धमर्हसि मुनिरुवाच ध्यायेत् सिंहहतं विनायकममुं दिग्बाहुमाद्ये युगे त्रेतायां तु मयूरवाहनममुं षड्बाहुकं सिद्धिदं द्वापारे तु गजाननं युगभुजं रक्ताङ्गरागं विभों तुर्ये तु द्विभुजं सिताङ्गरुचिरं सर्वार्थदं सर्वदा विनायकः शिखां पातु परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः ललाटं कश्यपः पातु भ्रियुगं तु महोदरः नयने भालचन्द्रस्तु गजास्यस्तोष्टपल्लवौ जिह्वां पातु गणक्रीडश्चिबुकं गिरिजासुतः वाचं विनायकः पातु दन्तान् रक्षतु विघ्नः श्रवणौ पाशपाणिस्तु नासिकां चिन्तितार्थदः गणेशस्तु मुखं कण्ठं पातु देवो गणञ्जयः स्कन्धौ पातु गजस्कन्धः स्तनौ विघ्नविनाशनः हृदयं गणनाथस्तु हेरम्बो जठरं महान् धराधरः पातु पार्श्वौ पृष्ठं विघ्नहरः शुभः लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः गणक्रीडो जानुसङ्घे ऊरो मङ्गलमूर्तिमान् एकदन्तो महाबुद्धिः पादौ गुल्फौ सदावतु क्षिप्रप्रसादनो बाहु पाणि आशाप्रपूरकः अङ्गुलिश्च नखान् पातु पद्महस्तोरिनाशनः सर्वाङ्गानि मयूरेषु विश्वव्यापी सदावतु अनुक्तमपि यत् स्थानं धूम्रकेतुः सदावतु आमोदस्त्वग्रतः पातु प्रमोदः पृष्ठतोऽवतु प्राच्यां रक्षतु बुद्धीशाम् आग्नेयां सिद्धिदायकः दक्षिणास्यामुमा पुत्रो नैऋत्यां तु गणेश्वरः प्रतीच्यां विघ्नहर्ताव्याद् वायव्यां गजकर्णकः कावेर्यां निधिपः पाया
दीशान्यामीशनन्दनः दिवाव्यादेकदन्तस्तु रात्रौ सन्ध्यासु विघ्नहृतं राक्षसासुरवेतालं ग्रहभूतपिशाचतः पाशाङ्कुशधरः पातु रजः सत्त्वतमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्ति तथा कुलं वपुर्धनं च धान्यं च गृहां दारान् सुतान् सखीन् सर्वायुधधरः पौत्रान् मयूरेशो वतात् सदा कपिलोजादिकं पातु गजाश्वान्विकटोऽवतु भूर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधीः न भयं जायते तस्य यक्षरक्ष्यः पिशाचतः त्रिसन्ध्यं जपते यस्तु वज्रसारतनुर्भवेत् यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेद्यस्तु विजयं चाप्नुयाद्रुतं मारणोच्चाटकाकर्षस्तम्भमोहनकर्मणि सप्तवारं जपेदेतद्दिनानामेकविंशतिं तत्तत्फलवाप्नोति साधको नात्र संशयः एकविंशतिवारं च पठेत्तावद्दिनानि यः कारागृहगतं सद्यो राज्ञा वध्यं च मोचयेत् राजदर्शनवेलायां पठेदेतत्त्रिवारतः स राजसंवशं नीत्वा प्रकृतेश्च सभां जयेत् इदं गणेशकवचं कश्यपेन समीरितं मुदगलाय च ये नाथ माण्डव्याय महर्षये मह्यं सप्राहु कृपया कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय देयं श्रद्धावते शुभं यस्यानेन कृता रक्षा न बाधास्य भवेत् क्वचित् राक्षसासुरवेतालं दैत्यदानवसम्भवा एषोचित्फलो दैत्यान् बाल्येऽपि नाशयत्यहो अग्रे किं कर्म कर्तेति न जाने मुनिसत्तमं दैत्यानानाविधा दुष्टाः साधु देवद्रुहः खलाः अतोऽस्य कण्ठे किञ्चित् त्वं रक्षार्थं बद्धमर्हसि मुनिरुवाच ध्यायेत् सिंहहतं विनायकममुं दिग्बाहुमाद्ये युगे त्रेतायां तु मयूरवाहनममुं षड्बाहुकं सिद्धिदं द्वापारे तु गजाननं युगभुजं रक्ताङ्गरागं विभों तुर्ये तु द्विभुजं सिताङ्गरुचिरं सर्वार्थदं सर्वदा विनायकः शिखां पातु परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः ललाटं कश्यपः पातु भ्रियुगं तु महोदरः नयने भालचन्द्रस्तु गजास्यस्तोष्टपल्लवौ जिह्वां पातु गणक्रीडश्चिबुकं गिरिजासुतः वाचं विनायकः पातु दन्तान् रक्षतु विघ्नः श्रवणौ पाशपाणिस्तु नासिकां चिन्तितार्थदः गणेशस्तु मुखं कण्ठं पातु देवो गणञ्जयः स्कन्धौ पातु गजस्कन्धः स्तनौ विघ्नविनाशनः हृदयं गणनाथस्तु हेरम्बो जठरं महान् धराधरः पातु पार्श्वौ पृष्ठं विघ्नहरः शुभः लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः गणक्रीडो जानुसङ्घे ओरो मङ्गलमूर्तिमान् एकदन्तो महाबुद्धिः पादौ गुल्फौ सदावतु क्षिप्रप्रसादनो बाहु पाणि आशाप्रपूरकः अङ्गुलिश्च नखान् पातु पदमहस्तोरिनाशनः
सर्वाङ्गानि मयूरेषु विश्वव्यापी सदावतु अनुक्तमपि यत् स्थानं धूम्रकेतुः सदावतु आमोदस्त्वग्रतः पातु प्रमोदः पृष्ठतोऽवतु प्राच्यां रक्षतु बुद्धीशाम् आग्नेयां सिद्धिदायकः दक्षिणास्यामुमापुत्रो नैऋत्यां तु गणेश्वरः प्रतीच्यां विघ्नहर्ताव्याद् वायव्यां गजकर्णकः कावेर्यां निधिपः पाया ईशान्यामीशनन्दनः दिवाव्यादेकदन्तस्तु रात्रौ सन्ध्यासु विघ्नहृतं राक्षसासुरवेतालं ग्रहभूतपिशाचतः पाशाङ्कुशधरः पातु रजः सत्त्वतमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्ति तथा कुलं वपुर्धनं च धान्यं च गृहान् दारान् सुतान् सखीन् सर्वायुधधरः पौत्रान् मयूरेशो वतात् सदा कपिलो जादिकं पातु गजाश्वान् विकटोऽवतु भूर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधीः न भयं जायते तस्य यक्षरक्ष्यः पिशाचतः त्रिसन्ध्यं जपते यस्तु वज्रसारतनुर्भवेत् यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेद्यस्तु विजयं चाप्नुयाद्रुतं मारणोच्चाटकाकर्षस्तम्भमोहनकर्मणि सप्तवारं जपेदेतद्दिनानामेकविंशतिं तत्तत्फलवाप्नोति साधको नात्र संशयः एकविंशतिवारं च पठेत्तावद्दिनानि यः कारागृहगतं सद्यो राज्ञा वध्यं च मोचयेत् राजदर्शनवेलायां पठेदेतत्त्रिवारतः स राजसंवशं नीत्वा प्रकृतेश्च सभां जयेत् इदं गणेशकवचं कश्यपेन समीरितं मुदगलाय च ये नाथ माण्डव्याय महर्षये मह्यं सप्राहु कृपया कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय देयं श्रद्धावते शुभं यस्यानेन कृता रक्षा न बाधास्य भवेत् क्वचित् राक्षसासुरवेतालं दैत्यदानवसम्भवा एषोचित्फलो दैत्यान् बाल्येऽपि नाशयत्यहो अग्रे किं कर्म कर्तेति न जाने मुनिसत्तमं दैत्यानानाविधा दुष्टाः साधु देवद्रुहः खलाः अतोऽस्य कण्ठे किञ्चित् त्वं रक्षार्थं बद्धमर्हसि मुनिरुवाच ध्यायेत् सिंहहतं विनायकममुं दिग्बाहुमाद्ये युगे त्रेतायां तु मयूरवाहनममुं षड्बाहुकं सिद्धिदं द्वापारे तु गजाननं युगभुजं रक्ताङ्गरागं विभों तुर्ये तु द्विभुजं सिताङ्गरुचिरं सर्वार्थदं सर्वदा विनायकः शिखां पातु परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः ललाटं कश्यपः पातु भ्रियुगं तु महोदरः नयने भालचन्द्रस्तु गजास्यस्तोष्टपल्लवौ जिह्वां पातु गणक्रीडश् चिबुकं गिरिजासुतः वाचं विनायकः पातु दन्तान् रक्षतु विघ्नः श्रवणौ पाशपाणिस्तु नासिकां चिन्तितार्थदः गणेशस्तु मुखं कण्ठं पातु देवो गणञ्जयः स्कन्धौ पातु गजस्कन्धः स्तनौ विघ्नविनाशनः हृदयं गणनाथस्तु
हेरम्बो जठरं महान् धराधरः पातु पार्श्वौ पृष्ठं विघ्नहरः शुभः लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः गणक्रीडो जानुसङ्घे ऊरो मङ्गलमूर्तिमान् एकदन्तो महाबुद्धिः पादौ गुल्फौ सदावतु क्षिप्रप्रसादनो बाहु पाणि आशाप्रपूरकः अङ्गुलिश्च नखान् पातु पदमहस्तोरिनाशनः सर्वाङ्गानि मयूरेषु विश्वव्यापी सदावतु अनुक्तमपि यत् स्थानं धूम्रकेतुः सदावतु आमोदस्त्वग्रतः पातु प्रमोदः पृष्ठतोऽवतु प्राच्यां रक्षतु बुद्धीशाम् आग्नेयां सिद्धिदायकः दक्षिणास्यामुमा पुत्रो नैऋत्यां तु गणेश्वरः प्रतीच्यां विघ्नहर्ताव्याद् वायव्यां गजकर्णकः कावेर्यां निधिपः पाया ईशान्यामीशनन्दनः दिवाव्यादेकदन्तस्तु रात्रौ सन्ध्यासु विघ्नहृतं राक्षसासुरवेतालं ग्रहभूतपिशाचतः पाशाङ्कुशधरः पातु रजः सत्त्वतमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्ति तथा कुलं वपुर्धनं च धान्यं च गृहान् दारान् सुतान् सखीन् सर्वायुधधरः पौत्रान् मयूरेशो वतात् सदा कपिलो जादिकं पातु गजाश्वान् विकटोऽवतु भूर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधीः न भयं जायते तस्य यक्षरक्ष्यः पिशाचतः त्रिसन्ध्यं जपते यस्तु वज्रसारतनुर्भवेत् यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेद्यस्तु विजयं चाप्नुयाद्रुतं मारणोच्चाटकाकर्षस्तम्भमोहनकर्मणि सप्तवारं जपेदेतद्दिनानामेकविंशतिं तत्तत्फलवाप्नोति साधको नात्र संशयः एकविंशतिवारं च पठेत्तावद्दिनानि यः कारागृहगतं सद्यो राज्ञा वध्यं च मोचयेत् राजदर्शनवेलायां पठेदेतत्त्रिवारतः स राजसंवशं नीत्वा प्रकृतेश्च सभां जयेत् इदं गणेशकवचं कश्यपेन समीरितं मुदगलाय च ये नाथ माण्डव्याय महर्षये मह्यं सप्राहु कृपया कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय देयं श्रद्धावते शुभं यस्यानेन कृता रक्षा न बाधास्य भवेत् क्वचित् राक्षसासुरवेतालं दैत्यदानवसम्भवा एषोचित्फलो दैत्यान् बाल्येऽपि नाशयत्यहो अग्रे किं कर्म कर्तेति न जाने मुनिसत्तमं दैत्यानानाविधा दुष्टाः साधु देवद्रुहः खलाः अतोऽस्य कण्ठे किञ्चित् त्वं रक्षार्थं बद्धमर्हसि मुनिरुवाच ध्यायेत् सिंहहतं विनायकममुं दिग्बाहुमाद्ये युगे त्रेतायां तु मयूरवाहनममुं षड्बाहुकं सिद्धिदं द्वापारे तु गजाननं युगभुजं रक्ताङ्गरागं विभों तुर्ये तु द्विभुजं सिताङ्गरुचिरं सर्वार्थदं सर्वदा विनायकः शिखां पातु परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः ललाटं कश्यपः पातु
व्रियुगं तु महोदरः नयने भालचन्द्रस्तु गजास्यस्तोष्टपल्लवौ जिह्वां पातु गणक्रीडश्चिबुकं गिरिजासुतः वाचं विनायकः पातु दन्तान् रक्षतु विघ्नः श्रवणौ पाशपाणिस्तु नासिकां चिन्तितार्थदः गणेशस्तु मुखं कण्ठं पातु देवो गणञ्जयः स्कन्धौ पातु गजस्कन्धः स्तनौ विघ्नविनाशनः हृदयं गणनाथस्तु हेरम्बो जठरं महान् धराधरः पातु पार्श्वौ पृष्ठं विघ्नहरः शुभः लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः गणक्रीडो जानुसङ्घे ऊरो मङ्गलमूर्तिमान् एकदन्तो महाबुद्धिः पादौ गुल्फौ सदावतु क्षिप्रप्रसादनो बाहु पाणि आशाप्रपूरकः अङ्गुलिश्च नखान् पातु पद्महस्तोरिनाशनः सर्वाङ्गानि मयूरेषु विश्वव्यापी सदावतु अनुक्तमपि यत् स्थानं धूम्रकेतुः सदावतु आमोदस्त्वग्रतः पातु प्रमोदः पृष्ठतोऽवतु प्राच्यां रक्षतु बुद्धिशाम् आग्नेयां सिद्धिदायकः दक्षिणास्यामुमा पुत्रो नैऋत्यां तु गणेश्वरः प्रतीच्यां विघ्नहर्ताव्याद् वायव्यां गजकर्णकः कावेर्यां निधिपः पाया ईशान्यामीशनन्दनः दिवाव्यादेकदन्तस्तु रात्रौ सन्ध्यासु विघ्नहृतं राक्षसासुरवेतालं ग्रहभूतपिशाचतः पाशाङ्कुशधरः पातु रजः सत्त्वतमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्ति तथा कुलं वपुर्धनं च धान्यं च गृहां दारान् सुतान् सखीन् सर्वायुधधरः पौत्रान् मयूरेशोऽवतात् सदा कपिलोजादिकं पातु गजाश्वान्विकटोऽवतु भूर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधीः न भयं जायते तस्य यक्षरक्ष्यः पिशाचतः त्रिसन्ध्यं जपते यस्तु वज्रसारतनुर्भवेत् यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेद्यस्तु विजयं चाप्नुयाद्रुतं मारणोच्चाटकाकर्षस्तम्भमोहनकर्मणि सप्तवारं जपेदेतद्दिनानामेकविंशतिं तत्तत्फलवाप्नोति साधको नात्र संशयः एकविंशतिवारं च पठेत्तावद्दिनानि यः कारागृहगतं सद्यो राज्ञा वध्यं च मोचयेत् राजदर्शनवेलायां पठेदेतत्त्रिवारतः स राजसंवशं नीत्वा प्रकृतेश्च सभां जयेत् इदं गणेशकवचं कश्यपेन समीरितं मुदगलाय च ये नाथ माण्डव्याय महर्षये मह्यं सप्राहु कृपया कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय देयं श्रद्धावते शुभं यस्यानेन कृता रक्षा न बाधास्य भवेत् क्वचित् राक्षसासुरवेतालं दैत्यदानवसम्भवा एषोचित्फलो दैत्यान् बाल्येऽपि नाशयत्यहो अग्रे किं कर्म कर्तेति न जाने मुनिसत्तमं दैत्यानानाविधा दुष्टाः साधु देवद्रुहः खलाः अतोऽस्य कण्ठे किञ्चित् त्वं रक्षार्थं बद्धमर्हसि मुनिरुवाच
ध्यायेत् सिंहहतं विनायकममुं दिग्बाहुमाद्ये युगे त्रेतायां तु मयूरवाहनममुं षड्बाहुकं सिद्धिदं द्वापारे तु गजाननं युगभुजं रक्ताङ्गरागं विभों तुर्ये तु द्विभुजं सिताङ्गरुचिरं सर्वार्थदं सर्वदा विनायकः शिखां पातु परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः ललाटं कश्यपः पातु भ्रियुगं तु महोदरः नयने भालचन्द्रस्तु गजास्यस्तोष्टपल्लवौ जिह्वां पातु गणक्रीडश्चिबुकं गिरिजासुतः वाचं विनायकः पातु दन्तान् रक्षतु विघ्नः श्रवणौ पाशपाणिस्तु नासिकां चिन्तितार्थदः गणेशस्तु मुखं कण्ठं पातु देवो गणञ्जयः स्कन्धौ पातु गजस्कन्धः स्तनौ विघ्नविनाशनः हृदयं गणनाथस्तु हेरम्बो जठरं महान् धराधरः पातु पार्श्वौ पृष्ठं विघ्नहरः शुभः लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः गणक्रीडो जानुसङ्घे ऊरो मङ्गलमूर्तिमान् एकदन्तो महाबुद्धिः पादौ गुल्फौ सदावतु क्षिप्रप्रसादनो बाहु पाणि आशाप्रपूरकः अङ्गुलिश्च नखान् पातु पद्महस्तोरिनाशनः सर्वाङ्गानि मयूरेषु विश्वव्यापी सदावतु अनुक्तमपि यत् स्थानं धूम्रकेतुः सदावतु आमोदस्त्वग्रतः पातु प्रमोदः पृष्ठतोऽवतु प्राच्यां रक्षतु बुद्धीशाम् आग्नेयां सिद्धिदायकः दक्षिणास्यामुमापुत्रो नैऋत्यां तु गणेश्वरः प्रतीच्यां विघ्नहर्ताव्याद् वायव्यां गजकर्णकः कावेर्यां निधिपः पाया ईशान्यामीशनन्दनः दिवाव्यादेकदन्तस्तु रात्रौ सन्ध्यासु विघ्नहृतं राक्षसासुरवेतालं ग्रहभूतपिशाचतः पाशाङ्कुशधरः पातु रजः सत्त्वतमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्ति तथा कुलं वपुर्धनं च धान्यं च गृहान् दारान् सुतान् सखीन् सर्वायुधधरः पौत्रान् मयूरेशोऽवतात् सदा कपिलो जादिकं पातु गजाश्वान् विकटोऽवतु भूर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधीः न भयं जायते तस्य यक्षरक्ष्यः पिशाचतः त्रिसन्ध्यं जपते यस्तु वज्रसारतनुर्भवेत् यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेद्यस्तु विजयं चाप्नुयाद्रुतं मारणोच्चाटकाकर्षस्तम्भमोहनकर्मणि सप्तवारं जपेदेतद्दिनानामेकविंशतिं तत्तत्फलवाप्नोति साधको नात्र संशयः एकविंशतिवारं च पठेत्तावद्दिनानि यः कारागृहे गतं सद्यो राज्ञा वध्यं च मोचयेत् राजदर्शनवेलायां पठेदेतत्त्रिवारतः स राजसंवशं नीत्वा प्रकृतेश्च सभां जयेत् इदं गणेशकवचं कश्यपेन समीरितं मुदगलाय च ये नाथ माण्डव्याय महर्षये मह्यं सप्राहु कृपया कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय
देयं श्रद्धावते शुभं यस्यानेन कृता रक्षा न बाधास्य भवेत् क्वचित् राक्षसासुरवेतालं दैत्यदानवसम्भवा एषोचित्फलो दैत्यान् बाल्येऽपि नाशयत्यहो अग्रे किं कर्म कर्तेति न जाने मुनिसत्तमं दैत्यानानाविधा दुष्टाः साधु देवद्रुहः खलाः अतोऽस्य कण्ठे किञ्चित् त्वं रक्षार्थं बद्धमर्हसि मुनिरुवाच ध्यायेत् सिंहहतं विनायकममुं दिग्बाहुमाद्ये युगे त्रेतायां तु मयूरवाहनममुं षड्बाहुकं सिद्धिदं द्वापारे तु गजाननं युगभुजं रक्ताङ्गरागं विभों तुर्ये तु द्विभुजं सिताङ्गरुचिरं सर्वार्थदं सर्वदा विनायकः शिखां पातु परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः ललाटं कश्यपः पातु भ्रियुगं तु महोदरः नयने भालचन्द्रस्तु गजास्यस्तोष्टपल्लवौ जिह्वां पातु गणक्रीडश्चिबुकं गिरिजासुतः वाचं विनायकः पातु दन्तान् रक्षतु विघ्नः श्रवणौ पाशपाणिस्तु नासिकां चिन्तितार्थदः गणेशस्तु मुखं कण्ठं पातु देवो गणञ्जयः स्कन्धौ पातु गजस्कन्धः स्तनौ विघ्नविनाशनः हृदयं गणनाथस्तु हेरम्बो जठरं महान् धराधरः पातु पार्श्वौ पृष्ठं विघ्नहरः शुभः लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः गणक्रीडो जानुसङ्घे ऊरो मङ्गलमूर्तिमान् एकदन्तो महाबुद्धिः पादौ गुल्फौ सदावतु क्षिप्रप्रसादनो बाहु पाणि आशाप्रपूरकः अङ्गुलिश्च नखान् पातु पद्महस्तोरिनाशनः सर्वाङ्गानि मयूरेषु विश्वव्यापी सदावतु अनुक्तमपि यत् स्थानं धूम्रकेतुः सदावतु आमोदस्त्वग्रतः पातु प्रमोदः पृष्ठतोऽवतु प्राच्यां रक्षतु बुद्धीशं आग्नेयां सिद्धिदायकः दक्षिणास्यामुमा पुत्रो नैऋत्यां तु गणेश्वरः प्रतीच्यां विघ्नहर्ताव्याद् वायव्यां गजकर्णकः कावेर्यां निधिपः पाया दीशान्यामीशनन्दनः दिवाव्यादेकदन्तस्तु रात्रौ सन्ध्यासु विघ्नहृतं राक्षसासुरवेतालं ग्रहभूतपिशाचतः पाशाङ्कुशधरः पातु रजः सत्त्वतमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्ति तथा कुलं वपुर्धनं च धान्यं च गृहान् दारान् सुतान् सखीन् सर्वायुधधरः पौत्रान् मयूरेशो वतात् सदा कपिलो जादिकं पातु गजाश्वान् विकटोऽवतु भूर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधीः न भयं जायते तस्य यक्षरक्ष्यः पिशाचतः त्रिसन्ध्यं जपते यस्तु वज्रसारतनुर्भवेत् यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेद्यस्तु विजयं चाप्नुयाद्रुतं मारणोच्चाटकाकर्षस्तम्भमोहनकर्मणि सप्तवारं जपेदेतद्दिनानामेकविंशतिं तत्तत्फलवाप्नोति साधको नात्र संशयः एकविंशतिवारं च
पठेत्तावद्दिनानि यः कारागृहे गतं सद्यो राज्ञा वध्यं च मोचयेत् राजदर्शनवेलायां पठेदेतत्त्रिवारतः स राजसं वशं नीत्वा प्रकृतेश्च सभां जयेत् इदं गणेशकवचं कश्यपेन समीरितं मुदगलाय च ये नाथ माण्डव्याय महर्षये मह्यं सप्राहु कृपया कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय देयं श्रद्धावते शुभं यस्यानेन कृता रक्षा न बाधास्य भवेत् क्वचित् राक्षसासुरवेतालं दैत्यदानवसम्भवा